नमस्काराः सुहृदः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे समेषां स्वागतम् अस्ति। अद्य 1,40,200तमः पाठः प्रारभ्यते। विगते पाठे ऊर्णुय आच्छादने इति धातोः लुट् लकारम् आरभ्य लृङ् लकारपर्यन्तं सर्वेषु लकारेषु रूपाणि निगदितानि। ततः अग्रे अद्य द्यु अभिगमने इति धातुम् आरभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। द्यु धातुः अभिगमने अर्थे वर्तते। उकारान्तो वर्तते, अतः तिप् सिप् मिप्सु पृत् प्रत्ययेषु हलादिषु किं भविष्यति? वृद्धि। येन सूत्रेण उतो वृद्धिर्लुकि हलि हलादौ एव भवति। लटि तु त्रयोपि हलादयः सन्ति, किन्तु त्रयोपि पितः सन्ति, किन्तु लोटि सेः स्थाने हौ आदेशे सः अपित् भवति। अपित्वात् तस्य न भवति, तस्मिन् परे न भवति वृद्धिः। उत्तम पुरुषे लोटि आडागमे कृते हलादित्वा भावात् वृद्धिर्न भवति। लङि लकारे तिपि मिपि वृद्धिर्भवति, तिपि सिपि वृद्धिर्भवति, किन्तु उत्तम पुरुषैकवचने मिपि अमादेशे हलादित्वा भावात् वृद्धिर्न भवति। तत्र गुणः एव भवति। विधिलिङि यासुडागमे सर्वेपि प्रत्ययाः हलादयः सञ्जाताः, परन्तु यासुटु ङित्वात् ङिच्च पिन्न इति पित्वा भावात् तत्र वृद्धिर्न भवति। इदानीं रूपाणि उच्यन्ते। यु धातुवत् धातुः अस्ति द्युः, तस्य रूपाणि द्यौति, द्युतः, द्युवन्ति, द्यौषि, द्युथः, द्युथ, द्यौमि, द्युवः, द्युमः। इमानि लटि लकारे रूपाणि। अयं धातुः परस्मैपदी वर्तते, यथा पूर्वम् उक्तं कौत्यन्ताः परस्मैपदिनः। यु धातुम् आरभ्य कुशब्दे इति धातुपर्यन्तं सर्वे धातवः परस्मैपदिनः सन्ति। मध्ये ऊर्णुय धातुः ङित्वात् उभयपदी अस्ति। अग्रे लिटि लकारे प्रक्रिया पूर्ववदेव, अतः रूपाणि उच्यन्ते। दुद्याव, दुद्युवतुः, दुद्युगुः, दुद्यविथ, दुद्योथ। अनिट्त्वात् थलि भारद्वाज नियमेन इडागमो भवति विकल्पेन। अग्रे दुद्युवथुः, दुद्युव, दुद्याव, दुद्यव, दुद्युविव, दुद्युविम। लुटि अनिट्त्वात् द्योता, द्योतारौ, द्योतारः, द्योतासि, द्योतास्थः, द्योतास्थ, द्योतास्मि, द्योतास्वः, द्योतास्मः। लृटि द्योष्यति, द्योष्यतः, द्योष्यन्ति, द्योष्यसि, द्योष्यथः, द्योष्यथ, द्योष्यामि, द्योष्यावः, द्योष्यामः। लोटि टिपि वृद्धिर्भविष्यति, सिपि हौ आदेशे ङित्वात् वृद्धिर्न भविष्यति, मिपि आडागमे हलादित्वा भावात् वृद्धिर्न भविष्यति। रूपाणि भवन्ति
द्यौतु द्युतात् द्युतां द्युवन्तु द्युहि द्युतात् द्युतं द्युत द्यवानि द्यवाव द्यवाम लङि अद्यौत अद्युताम अद्युवन अद्यौः अद्युतम अद्युत अद्यवम अद्युव अद्युम विधिलिंगी यथा पूर्वम उक्तम यासुटो ङित्वात् वृद्धिर्न भवति ङित्वात् गुणोपि न भवति अतः रूपाणि सन्ति द्यूयात् द्यूयातां द्यूयुः द्यूयाः द्यूयातं द्यूयात द्यूयां द्यूयाव द्यूयाम आशीर्लिंगी उकारस्य दीर्घो भवति द्यूयात् द्यूयास्तां द्यूयासुः द्यूयाः द्यूयास्तं द्यूयास्त द्यूयासं द्यूयास्व द्यूयास्मा लुङि अनिट्कत्वात् सिचः इडागमाभावे धातोः उकारस्य वृद्धिर्भवति वृद्ध्यर्थं सूत्रमस्ति सिचि वृद्धिः परस्मैपदेषु तेन रूपाणि भवन्ति अद्यौषीत् अद्यौष्टाम् अद्यौषुः अद्यौषीः अद्यौष्टम् अद्यौष्ट अद्यौषम् अद्यौष्व अद्यौष्मा लिङि धातोः गुणे स्य प्रत्यये अनिट्कत्वात् इडभावे रूपाणि सन्ति अद्योष्यत् अद्योष्यताम् अद्योष्यन् अद्योष्यः अद्योष्यतम् अद्योष्यत अद्योष्यम् अद्योष्याव अद्योष्यामः अत्र ग्रंथे द्यौति इति एकं रूपं लटि लकारे लिखितम् अग्रे द्योता अनिट्कत्वं दर्शयितुं लुटि लकारे एकं रूपम् अन्यानि रूपाणि अस्माभिः उक्तानि एव अग्रे धातुरस्ति षु प्रसवैश्वर्ययोः षु धातुः शोपदेशः वर्तते धात्वादेः सहसा मूर्धन्यस्य दन्त्यादेशो भवति अयं धातुः प्रसवे अर्थे अपि वर्तते ऐश्वर्ये अर्थे अपि वर्तते ऐश्वर्यम् ईश्वरी भवनं प्रसवः अत्र प्राणिगर्भविमोचनं नास्ति तर्हि प्रसवशब्दस्य कः अर्थः तो यथा भ्वादिप्रकरणे तत्रापि अयं धातुः वर्तते अनयोरेव अर्थयोः तत्रापि उक्तं प्रसवः अभ्यनुज्ञानं तथैव अत्रापि अर्थः उक्तः अभ्यनुज्ञानम् अर्थात् अनुमतिः सुधातोः भ्वादौ तु शपि गुणे अवादेशे सवति सवतः इत्यादि निरूपाणि भवन्ति अत्र लटि लकारे तेपि शिपि मिपि वृद्धौ अन्यत्र ङित्वात् गुणाभावे रूपाणि भवन्ति सौति सुतः सुबन्ति सौषि सुथः सुथ सौमि सुवः सुमः लिटि लकारे धातोर्द्वित्वे अभ्यासे उकारः वर्तते इण् तस्मात् परस्य उत्तरखण्डे सकारस्य आदेशरूपस्य षत्वं भवति आदेशप्रत्यययोः अतः रूपाणि भवन्ति सुषाव सुषुवतुः सुषुभुः सुषविथ सुषोथ सुषुवथुः सुषुव सुषाव सुषव सुषुभिम सुषुभिव सुषुभिम लुटि अनिट्कत्वात् तासेः इडागमो न भवति धातोर्गुणो भवति रूपाणि भवन्ति सोता सोतारौ सोतारः सोतासि सोतास्थ सोतास्थ सोतास्मि सोतास्वः सोतास्म
लृटि शोष्यति शोष्यतः शोष्यन्ति शोष्यसि शोष्यथ शोष्यथ शोष्यामि शोष्यावः शोष्यामः। लोटि सौतु सुतात् सुतां सुबन्तु सुहि सुतात् सुतं सुत सवानि सवाव सवामः। सुत इति पुत्रपर्यायस्य सुत शब्दस्य संबोधने एकवचने रूपं तत् सुबन्तम् ऐदं मध्यम पुरुष बहुवचने सुत इति तिङन्तं रूपम्। लटि लोटि लकारे रूपाणि उक्तानि अग्रे लङि लकारे असौत् असुताम् असुवन् असौः असुतम् असुत असवम् असुव असुमा। अग्रे विधिलिङ्गि सुयात् सुयातां सुयुः सुयाः सुयातं सुयात सुयां सुयाव सुयाम। आशीर्लिङ्गि सुयात् सुयास्तां सुयासुः सुयाः सुयास्तं सुयास्त सुयासं सुयास्व सुयास्म। लुङि अत्र रूपं लिखितम् अस्ति लुटः सोता। लुङि इडागम विषये चिंता कार्या। सूत्रमस्ति स्तु सु धूइभ्यः परस्मैपदेषु भ्वादौ सुधातोः प्रकरणे तत्सूत्रम् उपन्यस्तम् अस्ति। तेन सूत्रेण किं भवति? सुधातोः परस्य सिचः इडागमो भवति परस्मैपदे। अयमपि सुधातुः वर्तते। अतः यथा भ्वादौ सुप्रसवैश्वर्ययोः इति धातोः इडागमो विहितः असावीत् इति रूपम् उक्तं तथैव अत्रापि भवितुम् अर्हति। किन्तु अत्र रूपं लिखितम् असौषीत् इडभाव पक्षे रूपं लिखितम्। इडभावः कथं? तत्र स्तु सु धूइभ्यः परस्मैपदेषु इति सूत्रे लिखितम् अस्ति मूले पूर्वम् अपि स्तु धातुः वर्तते। सुधातोः पूर्वं कः वर्तते? स्तु धातुः। सः ञित् अस्ति। ष्टुञ् स्तुतौ ञित् वर्तते। सुधातोः परः धातुः अस्ति धूय धातुः। सोपि ञित् वर्तते। पूर्वोत्तराभ्यां ञिद्भ्यां साहचर्यात् अत्र सुधातुः अपि ञित् एव ग्राह्यः इत्यपि मतं वर्तते। साहचर्यं भवति सदृशयोरेव सहचरणं भवति। पूर्वः अस्ति स्तु सोपि ञित्, परः अस्ति धू सोपि ञित्। तयोः ञुतोः साहचर्येण मध्यस्थः यः सुधातुः सोपि ञित् ग्राह्यः। यः ञित् वर्तते सुधातुः कः वर्तते ञित्? शून्य अभिशवे स्वादि प्रकरणस्य प्रथमः धातुः शून्य धातुः ञित् वर्तते। तस्यैव ग्रहणं सूत्रे मन्तव्यम् इति एकः पक्षः। तत्पक्षे अयं धातुः ञित् नास्ति। अतः अस्य इडागमो न भविष्यति। अवगतम्? इडागमः कस्य भविष्यति? यः ञित् वर्तते स्वादिगण पठितः शून्य अभिशवे तस्य भविष्यति इडागमः। अयं तु ञित् नास्ति। अतः अस्य इडागमो न भवति इति एकः पक्षः वर्तते। तत्पक्षाभिप्रायेण असौषीत् इति रूपं लिखितं। परन्तु भ्वादौ
यह सुधातु सोपि हीत नास्ति तत्र रूपम लिखितम अस्ति असाभि तत्र इडागमः विहितः इडागमार्थम एव तत्र सुधातु प्रकरणे एव इदं सूत्रम उल्लिखितं वर्तते। असावीत इति रूपम दर्शयित्वा अनन्तरम् उक्तं पूर्वोत्तराभ्यां यद्भ्यां साहचर्यात् सुयः एव ग्रहणम् अयमपि एकः पक्षः। तन्मते ञित्वा भावात् अत्रापि अभ्वादौ अपि इटेन न भवि इटा न भवितव्यम् इत्यपि एकः पक्षः। तो मतान्तरेण पक्षद्वयं यदि इतः एव ग्रहणं भवति तर्हि स्वादिपठितस्यैव भवति इडागमः अयति यदि सामान्येन सर्वेषां सुधातूनां ग्रहणं स्वीक्रियते तर्हि अस्यापि भ्वादिपठितस्यापि किञ्च स्वादिपठितस्यापि सर्वेषामपि भवति इडागमः। अत्र ईद ग्रहण पक्षम आश्रित्य असौषीत इति रूपम लिखितम् अवगम्यते। तन्मतानुसारं इडागमा भावे रूपाणि भवन्ति धातोः उकारस्य सिचि वृद्धि परस्मैपदेषु इति वृद्धौ सत्याम् असौषीत असौष्टाम असौषुः असौषीः असौष्टम असौष्ट असौषम असौष्व असौष्मा। लृटि लृङि लृङि असोष्यत असोष्यताम असोष्यन् असोष्यः असोष्यतम असोष्यत असोष्यम असोष्याव असोष्याम। एवं सुधातोः रूपाणि। अग्रे अस्ति कुधातुः एतद् धातुपर्यन्तम् एव परस्मैपदिनः सन्ति। अग्रे ष्टुञ् इत्यादयः ञित्वात् उभयपदिनः भवन्ति। कुधातोः अपि रूपाणि तथैव। लटि कौति कुतः कुवन्ति कौशि कुथः कुथ कौमि कुवः कुमः। कुतः इति अव्ययमपि वर्तते। कुतः कस्मात् स्थानात् कस्मात् देशात् कुतः इति तिङन्तम् अपि पदं वर्तते। लिटि धातोर्द्वित्वे अभ्यासिक अकारस्य कुहोश्चु इति चुत्वे चकारे तस्य चर्त्वे चकारे रूपाणि भवन्ति। चुकाव चुकुवतु चुकुवुः चुकविथ चुकोथ चुकुवथु चुकुव चुकाव चुकव चुकुविव चुकुविमा। वमयोस्तु क्रादिनियमेन इडागमो नित्यं भवति। थलि भारद्वाज नियमेन विकल्पेन भवति। लुटि कोता कोतारौ कोतारः कोतासि कोतास्थः कोतास्थ कोतास्मि कोतास्वः कोतास्मः। लृटि कोष्यति कोष्यतः कोष्यन्ति कोष्यसि कोष्यथः कोष्यथ कोष्यामि कोष्यावः कोष्यामः। लोटि कौतु कुतात् कुताम कुवन्तु कुहि कुतात् कुतम कुत कवानि कवाव कवामः। लङि अकौत अकुताम अकुवन अकौः अकुतम अकुत अकवम अकुव अकुमा। विधिलिङि कुयात् कुयाताम कुयुः कुयाः कुयातम कुयात कुयाम कुयाव कुयाम। आशीर्लिङि कुयात् कुयास्ताम कुयासुः कुयाः कुयास्तम कुयास्त कुयासम कुयास्व कुयास्म। लुङि अकौषीत अकौष्टाम अकौषुः अकौषीः अकौष्टम अकौष्ट अकौशम अकौष्व अकौष्म। लृङि अकोष्यत अकोष्यताम अकोष्यन् अकोष्यः अकोष्यतम अकोष्यत
अकोष्यम अकोष्याव अकोष्याम। अग्रे अस्ति ष्टुय स्तुतौ। स्तुत्यर्थकः धातुः वर्तते। ईत् वर्तते, ईत्वात् उभयपदी अस्ति। किंच शोपदेशः अस्ति। षकारस्य धात्वादेः शः सः इति दन्त्यादेशे मूर्धन्यषकार निवृत्तौ तन्निमित्तकं ष्टुत्वम् अपि निवर्तते। निमित्तापाये नैमित्तिकस्याप्यपायः। ष्टुत्व निवृत्तौ धातुरूपं भवति स्तु इति। अस्य स्तु धातोः विकल्पेन ईडागमो भवति। हलादेः सार्वधातुकस्य तिङः। सूत्रं किमस्ति? तु रु स्तु शम्यमः सार्वधातुके। एतेन सूत्रेण किं भवति? हलादेः सार्वधातुकस्य तिङः विकल्पेन ईट् आगमो भवति। ङिताम् अपि भवति। केवलं पिताम् एव न, ङिताम् अपि। किम्? ईडागमः करो ईडागमं विदधाति। ईडागम विधानाय सूत्रं किं वर्तते? तु रु स्तु शम्यमः सार्वधातुके। स्तुषु धुयिभ्यः परस्मैपदेषु इत्यनेन तु वृद्धिर्भवति। परस्मैपदे इडागम वृद्धिर्न इडागम परस्मैपद पर के सिचः इडागमो भवति। किम्? इदानीमेव उक्तम्। असौषीत् इति रूपप्रसङ्गे उक्तम्। तेन सिचः इडागमो भवति। केन? स्तुषु धूयिभ्यः परस्मैपदेषु इत्यनेन। ईडागमः केन भवति? तु रु स्तु शम्यमः सार्वधातुके। पूर्वं तु धातोः रु धातोश्च प्रसङ्गे तत्सूत्रम् आगतं। रौति रवेति तौति तवीति इति रूपम् उक्तम्। हलादेः सार्वधातुकस्य तिङः भवति ईडागमः। स च विकल्पे न भवति। अतः ईडागम पक्षे एकं रूपम्, ईडागमाभावे द्वितीयं रूपम्। अजादेर्न भवति इति ध्यातव्यम्। तेन ईडागम पक्षे रूपाणि भवन्ति अथवा द्वे अपि रूपे सहैव वक्तव्ये। किं? सर्वत्र तु न भवति। अजादि विषये ईडागमाभावात् लटि रूपाणि भवन्ति रौति रवीति। स्तु धातुः अस्ति। स्तौति स्तवीति। यथा रु धातोः रौति रवीति तथा अस्य सुधातोः स्तौति स्तवीति। स्तुतः स्तुवीतः। बहुवचने अजादित्वात् नास्ति ईट्। तत्र एकमेव रूपं स्तुवन्ति। मध्यम पुरुषे स्तौषि स्तवीषि। स्तुथः स्तुवीथः। स्तुथ स्तुवीथ। उत्तम पुरुषे स्तौमि स्तवीमि। स्तुवः स्तुवीवः। स्तुमः स्तुवीमः। परस्मैपदे एतानि रूपाणि। अयं धातुः ङित्वात् उभयपदी वर्तते। अतः आत्मनेपदे अपि रूपाणि वक्तव्यानि। आत्मनेपदे रूपाणि भवन्ति स्तुते स्तुवीते स्तुवाते स्तुवते। द्विवचन बहुवचनयोः अजादित्वात् ईट् नास्ति। मध्यम पुरुषे स्तुषे स्तुवीषे स्तुवाथे स्तुध्वे स्तुवीध्वे। उत्तम पुरुषे स्तुवे स्तुवहे स्तुवीवहे स्तुमहे स्तुवीमहे। एवं उभयोः पदयोः रूपाणि जातानि। परस्मैपदे प्रथम पुरुष बहुवचने अन्तेः न भवति अजादित्वात्। आत्मनेपदे आतामः झस्य अदादेशे तस्यापि अजादित्वात् न भवति। मध्यम पुरुषे आथामः न भवति। उत्तम पुरुषे इटः न भवति। अन्येषां भवन्ति।
लिटि लकारे वदन्तु रूपाणि शोपदेशत्वात् शकारस्य सकारादेशे कृते आदेशरूपः सकारः वर्तते। अभ्यासात् इणः परस्य तस्य सकारस्य षत्वे मूर्धन्य शकार योगे तकारस्य ष्टुत्वे रूपाणि भवन्ति। तुष्टाव तुष्टुवतुः तुष्टुवुः। मध्यम पुरुषैक वचने तुष्टोथ एकमेव रूपम्। अत्र नास्ति भारद्वाज नियमः। कुतः? क्रादिषु स्तु धातोः पाठः वर्तते। क्री श्री भ्री भ्री स्तु द्रु श्रु श्रुवो लिटि। स्तु धातोः इडागमो न भवति। अतः रूपं भवति किं? तुष्टोथ एकमेव। अग्रे तुष्टुवथुः तुष्टुव तुष्टाव तुष्टव तुष्टुव तुष्टुविव तुष्टुविमा। किम्? क्रादिनियमेन किं भवति? इडागम निषेधो भवति। केषां? क्री श्री भ्री भ्री एतेषां चतुर्णां स्तु द्रु श्रु श्रु एतेषां च चतुर्णाम्। अतः स्तु धातोः लिटि इडागमो न भवति सर्वथा। अतः किं भवति? तुष्टुव तुष्टुम इति रूपं भवति। आत्मनेपदे तुष्टुवे तुष्टुवाते तुष्टुवीरे तुष्टुविषे तुष्टुवाथे तुष्टुद्वे तुष्टुवे तुष्टुवे तुष्टुवहे तुष्टुमहे। अग्रे लुटि लकारे स्तोता स्तोतारौ स्तोतारः स्तोतासि स्तोतास्थः स्तोतास्थ स्तोतास्मि स्तोतास्वः स्तोतास्मः। आत्मनेपदे स्तोता स्तोतारौ स्तोतारः स्तोतासे स्तोतासाते स्तोताद्वे स्तोताहे स्तोतास्वहे स्तोतास्महे। लिटि स्तोष्यति स्तोष्यतः स्तोष्यन्ति स्तोष्यसि स्तोष्यथः स्तोष्यथ स्तोष्यामि स्तोष्यावः स्तोष्यामः। आत्मनेपदे स्तोष्यते स्तोष्येते स्तोष्यन्ते स्तोष्यसे स्तोष्येते स्तोष्यद्वे स्तोष्ये स्तोष्यावहे स्तोष्यामहे। लोटि स्तौतु स्तवीतु स्तुतात् स्तुवीतात् चत्वारि रूपाणि एकवचने। तातङ्गादेश पक्षे रूपद्वयं तातङ्गादेशाभावे रूपद्वयम्। अग्रे स्तुतां स्तुवीतां स्तुवन्तु। मध्यम पुरुषैक वचने स्तुहि स्तुवीः स्तुतात् स्तुवीतात् चत्वारि। अग्रे स्तुतं स्तुवीतं स्तुता स्तुवीता स्तवानि स्तवाव स्तवाम। आत्मनेपदे स्तुतां स्तुवीतां स्तुवातां स्तुवतां स्तुष्व स्तुवीष्व स्तुवाथां स्तुध्वं स्तुवीध्वं स्तवै स्तवावहै स्तवामहै। लङि अस्तौत् अस्तवीत् अस्तवीत्। टिप् प्रत्ययः पित् वर्तते तस्मिन् परे तु गुणो भवति। टिप् पित् अस्ति पिति परे गुणो भवति। यथा लटि किं रूपं भवति? स्तौति स्तवीति तत्र गुणो भवति न। ङित्सु गुणो न भवति। किमत्र प्रश्नः कर्तव्यः। क्रियताम् क्रियताम्। उभङ्गादेशः तदा भवति यदा गुणो न भवति। गुणः कुत्र न भवति? ङिति परे गुणो न भवति। किङ्ति च इति निषेधात्। टिप् सिप् मिप्सु तु पित्वात् गुणः प्रवर्तते एव। तत्र तु निषेधो नास्ति। लटि रूपं नोक्तं स्तौति स्तवीति स्तौषि स्तवीषि स्तौमि स्तवीमि। टिपि सिपि मिपि गुणो भवति। अन्येषु तादिषु
तशादिषु गुणो न भवति ङित्वात् तत्र उभङ्गादेशो भवति। अवगतम्? अतः लङि रूपं भवति अस्तौत् अस्तवीत् अस्तुताम् अस्तुवीताम् अत्र भवति उभम्। अस्तुवन् अस्तौः अस्तवीः अस्तुतम् अस्तुवीतम् अस्तुता अस्तुवीता अस्तवम् अत्र गुणो भवति अमीपरे। अस्तुव अस्तुवीव अस्तुवीव अस्तुम अस्तुवीम एतानि रूपाणि परस्मैपदे उक्तानि। इदानीम् आत्मनेपदे तत्र सर्वेषु प्रत्ययेषु ङित्वात् गुणाभावः उभङ् भवति। अस्तुत अस्तुवीत अस्तुवाताम् अस्तुवत अस्तुथाः अस्तुवीथाः अस्तुवाथाम् अस्तुध्वम् अस्तुवीध्वम् अस्तुवी अस्तुवहि अस्तुवीवहि अस्तुमहि अस्तुवीमहि। लङि रूपाणि जातानि। विधिलिङि सर्वत्र सर्वत्र ईडागमो भवति विकल्पेन। ईडागमा भावपक्षे स्तुयात् स्तुयातां स्तुयुः स्तुयाः स्तुयातं स्तुयात स्तुयां स्तुयाव स्तुयाम। ईट् पक्षे स्तुवीयात् स्तुवीयातां स्तुवीयुः स्तुवीयाः स्तुवीयातं स्तुवीयात स्तुवीयां स्तुवीयाव स्तुवीयाम। आशीर्लिङि स्तूयात् स्तूयास्तां स्तूयासुः स्तूयाः स्तूयास्तं स्तूयाष्ट स्तूयासं स्तूयास्व स्तूयास्म। आशीर्लिङि परस्मैपदे एतानि रूपाणि। उकारस्य दीर्घो भवति अकृत् सार्वधातुकयोर् दीर्घः। कः प्रश्नः अस्ति? क्रियतां प्रश्नः क्रियतां। कः अस्ति प्रश्नः? का शङ्का? का शङ्का? विधिलिङि लकारे उकारः ह्रस्वो भवति स्तुयात्। आशीर्लिङि उकारस्य दीर्घो भवति। विधिलिङि सर्वेषां सकाराणां लोपो भवति सर्वेषु प्रत्ययेषु। अत्र सर्वत्र लोपो नास्ति। विधिलिङि तु लिङ्गः सलोपो नन्त्यस्य इत्यनेन सकारलोपो भवति। अत्र तु यत्र सकारादिः संयोगः अस्ति संयोगादिः सकारः अस्ति तत्र भवति, अन्यत्र सकारः श्रूयते। स्तूयात् स्तूयास्तां स्तूयासुः एतानि रूपाणि आशीर्लिङि। विधिलिङि तु स्तुयात् स्तुयातां स्तुयुः। भेदः अवगतः? आशीर्लिङ्गः परस्मैपदे रूपाणि अवगतानि। स्तुयात् स्तुय वद स्तूयात् आशीर्लिङि दीर्घ उकारः। स्तूयात् मूर्धन्यः कुतः? मूर्धन्यस्तु तत्र भविष्यति यत्र यत्र ष्टुत्वं भविष्यति, यत्र सकारस्य षत्वं भविष्यति ष्टुत्वं भविष्यति तत्र उपसर्गात् परस्य। उपसर्गात् परस्य उपसर्गात् सुनोति सुभति स्यति स्तौति स्तोभति स्थाः सेनय सेदसिच संज स्वंजाम इति सूत्रेण यदा उपसर्गस्थात् निमित्तात् परस्य सकारस्य षत्वं भविष्यति तदा तकारस्य ष्टुत्वे भविष्यति। अत्र तु उपसर्गः न प्रयुक्तः, अतः स्तूयात्। अवगतम्? अग्रे आत्मनेपदे आत्मनेपदे किं रूपं भवति? धातोः अनिट्त्वात् स्युडागम विशिष्टस्य प्रत्ययस्य इडागमस्तु न भवति। धातोः गुणो भवति, अतः रूपाणि भवन्ति स्तोषीष्ट स्तोषीयास्तां स्तोषीयासुः स्तोषीरन् स्तोषीष्ठाः स्तोषीयास्तां स्तोषीढ्वं स्तोषीय स्तोषीवहि स्तोषीमहि। आशीर्लिङ्गि रूपाणि उक्तानि। अग्रे लुङि लकारे लुङि लकारे इडागमो भविष्यति। धातोः अनिट्कत्वेपि इदानीमेव सूत्रम् उक्तं स्तु सु द्वुभ्यः परस्मैपदेषु। तत्र स्तु धातुः अस्ति परस्मैपदे, आत्मनेपदे न। स्तु धातोः परस्य सिचः इडागमे धातोः उकारस्य वृद्धौ सिचि वृद्धि परस्मैपदेषु
किं रूपं भवति अस्तावीत् अस्ताविष्टाम् अस्ताविषुः अस्तावीः अस्ताविष्टम् अस्ताविष्ट अस्ताविषम् अस्ताविश्व अस्ताविष्म। आत्मनेपदे तत्र इडागमः नास्ति, वृद्धिरपि नास्ति, धातुः गुणो भवति। अस्तोष्ट अस्तोषाताम् अस्तोषत अस्तोष्ठाः अस्तोषाथाम् अस्तोढ्वम् अस्तोषि अस्तोष्वहि अस्तोष्महि। लृङि परस्मैपदे अस्तोष्यत् अस्तोष्यताम् अस्तोष्यन् अस्तोष्यः अस्तोष्यतम् अस्तोष्यत अस्तोष्यम् अस्तोष्याव अस्तोष्याम। आत्मनेपदे अस्तोष्यत अस्तोष्येताम् अस्तोष्यन्त अस्तोष्यथा अस्तोष्येथाम् अस्तोष्यध्वम् अस्तोष्ये अस्तोष्यावहि अस्तोष्यामहि। एवं रूपाणि सर्वाणि उक्तानि, कानिचन रूपाणि ग्रंथे लिखितानि। स्तौति स्तवीति लटि लकारे एकवचने प्रथम पुरुषे, स्तुतः स्तुभितः द्विवचने, स्तुते स्तुवाते आत्मनेपदे, स्तुते स्तुभीते आत्मनेपदे एकवचने, स्तुषु धूम्भ्य इति इट् अस्तावीत्। प्राक्षितादड् व्यवायेपि इति षत्वम् अभ्यष्टौत्। अभि इति उपसर्गात् परस्य अड् व्यवधानेपि स्तु धातोः सकारस्य भवति षत्वम्। केन सूत्रेण? षत्वार्थम् अत्र सूत्रं वर्तते प्राक्षिता दड् व्यवायेपि। शीतात् प्राक् वर्तते, परिनिबिभ्य सेवसित इति सूत्रे शीतग्रहणम् अस्ति, तस्मात् प्राक् पंचदशानां धातूनां ग्रहणम् अस्ति, सुनोति सुबति इत्यादीनां, तन्मध्ये अयं वर्तते। अतः शीतात् प्राग्वर्तित्वात् अस्य धातोः सकारस्य षत्वम् अकार व्यवधानेपि भवति। सकारस्य षत्वे तकारस्य ष्टुत्वे रूपं भवति अभ्यष्टौत्। यत्र परि नि वि इत्येते उपसर्गाः भवन्ति तत्र तु शिवादीनां बाड् व्यवायेपि इति सूत्रेण विकल्पेन इडागमो भवति। यथा पर्यष्टौत् पर्यस्तौत्, अत्र षत्वपक्षे पर्यष्टौत्, षत्वाभावपक्षे पर्यस्तौत् इति रूपद्वयम्। एवं अन्यान्यपि रूपाणि ऊहनीयानि। अत्रैव भवतु पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।